विश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते। रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते। रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते। रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम्। धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम्। धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम्। धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम्। धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते। पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम्। धान्यलक्ष्मीं नमोऽस्तुते, धान्यलक्ष्मीं नमोऽस्तुते, धान्यलक्ष्मीं नमोऽस्तुते, धान्यलक्ष्मीं नमोऽस्तुते। पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम्। धान्यलक्ष्मीं नमोऽस्तुते, धान्यलक्ष्मीं नमोऽस्तुते, धान्यलक्ष्मीं नमोऽस्तुते, धान्यलक्ष्मीं नमोऽस्तुते। पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं
धान्यलक्ष्मीं नमाम्यहम् धान्यलक्ष्मीं नमोऽस्तु ते धान्यलक्ष्मीं नमोऽस्तु ते धान्यलक्ष्मीं नमोऽस्तु ते धान्यलक्ष्मीं नमोऽस्तु ते पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम् धान्यलक्ष्मीं नमोऽस्तु ते धान्यलक्ष्मीं नमोऽस्तु ते धान्यलक्ष्मीं नमोऽस्तु ते धान्यलक्ष्मीं नमोऽस्तु ते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सन्तानदायिनीं देवीं सन्तानलक्ष्मीं नमाम्यहम् सन्तानलक्ष्मीं नमोऽस्तु ते सन्तानलक्ष्मीं नमोऽस्तु ते सन्तानलक्ष्मीं नमोऽस्तु ते सन्तानलक्ष्मीं नमोऽस्तु ते पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सन्तानदायिनीं देवीं सन्तानलक्ष्मीं नमाम्यहम् सन्तानलक्ष्मीं नमोऽस्तु ते सन्तानलक्ष्मीं नमोऽस्तु ते सन्तानलक्ष्मीं नमोऽस्तु ते सन्तानलक्ष्मीं नमोऽस्तु ते पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सन्तानदायिनीं देवीं सन्तानलक्ष्मीं नमाम्यहम् सन्तानलक्ष्मीं नमोऽस्तु ते सन्तानलक्ष्मीं नमोऽस्तु ते सन्तानलक्ष्मीं नमोऽस्तु ते सन्तानलक्ष्मीं नमोऽस्तु ते पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सन्तानदायिनीं देवीं सन्तानलक्ष्मीं नमाम्यहम् सन्तानलक्ष्मीं नमोऽस्तु ते सन्तानलक्ष्मीं नमोऽस्तु ते सन्तानलक्ष्मीं नमोऽस्तु ते सन्तानलक्ष्मीं नमोऽस्तु ते विविधविद्यान् संधात्री बुद्धिसिद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् विद्यालक्ष्मीं नमोऽस्तु ते
विद्यालक्ष्मी नमोऽस्तु ते विद्यालक्ष्मी नमोऽस्तु ते विद्यालक्ष्मी नमोऽस्तु ते विविध विद्यान् संधात्री बुद्धिसिद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् विद्यालक्ष्मी नमोऽस्तु ते विद्यालक्ष्मी नमोऽस्तु ते विद्यालक्ष्मी नमोऽस्तु ते विद्यालक्ष्मी नमोऽस्तु ते विविध विद्यान् संधात्रीं बुद्धिसिद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् विद्यालक्ष्मी नमोऽस्तु ते विद्यालक्ष्मी नमोऽस्तु ते विद्यालक्ष्मी नमोऽस्तु ते विद्यालक्ष्मी नमोऽस्तु ते विविध विद्यान् संधात्रीं बुद्धिसिद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् विद्यालक्ष्मी नमोऽस्तु ते विद्यालक्ष्मी नमोऽस्तु ते विद्यालक्ष्मी नमोऽस्तु ते विद्यालक्ष्मी नमोऽस्तु ते सौशील्यां सुखसम्पत्प्रदायिनीं जगन्मातरं सुलभाम् आदिलक्ष्मीं नमाम्यहम् आदिलक्ष्मी नमोऽस्तु ते आदिलक्ष्मी नमोऽस्तु ते आदिलक्ष्मी नमोऽस्तु ते आदिलक्ष्मी नमोऽस्तु ते नित्यसौभाग्यसौशील्यां सुखसम्पत्प्रदायिनीं जगन्मातरं सुलभाम् आदिलक्ष्मीं नमाम्यहम् आदिलक्ष्मी नमोऽस्तु ते आदिलक्ष्मी नमोऽस्तु ते आदिलक्ष्मी नमोऽस्तु ते आदिलक्ष्मी नमोऽस्तु ते नित्यसौभाग्यसौशील्यां सुखसम्पत्प्रदायिनीं जगन्मातरं सुलभाम् आदिलक्ष्मीं नमाम्यहम् आदिलक्ष्मी नमोऽस्तु ते आदिलक्ष्मी नमोऽस्तु ते आदिलक्ष्मी नमोऽस्तु ते आदिलक्ष्मी नमोऽस्तु ते नित्यसौभाग्यसौशील्यां सुखसम्पत्प्रदायिनीं जगन्मातरं सुलभाम् आदिलक्ष्मीं नमाम्यहम् आदिलक्ष्मी नमोऽस्तु ते आदिलक्ष्मी नमोऽस्तु ते आदिलक्ष्मी नमोऽस्तु ते आदिलक्ष्मी नमोऽस्तु ते सर्वशक्तिस्वरूपाञ्च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीदेवी विजयलक्ष्मीं नमाम्यहम् विजयलक्ष्मी नमोऽस्तु ते विजयलक्ष्मी नमोऽस्तु ते विजयलक्ष्मी नमोऽस्तु ते विजयलक्ष्मी नमोऽस्तु ते सर्वशक्तिस्वरूपाञ्च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीदेवी विजयलक्ष्मीं नमाम्यहम् विजयलक्ष्मी नमोऽस्तु ते विजयलक्ष्मी नमोऽस्तु ते विजयलक्ष्मी नमोऽस्तु ते विजयलक्ष्मी नमोऽस्तु ते सर्वशक्तिस्वरूपाञ्च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीदेवीं विजयलक्ष्मीं नमाम्यहम् विजयलक्ष्मी नमोऽस्तु ते
विजयलक्ष्मी नमोस्तुते विजयलक्ष्मी नमोस्तुते विजयलक्ष्मी नमोस्तुते सर्वशक्ति स्वरूपाञ्च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीदेवीं विजयलक्ष्मीं नमाम्यहम् विजयलक्ष्मी नमोस्तुते विजयलक्ष्मी नमोस्तुते विजयलक्ष्मी नमोस्तुते विजयलक्ष्मी नमोस्तुते अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् सर्वलक्ष्मी नमोस्तुते सर्वलक्ष्मी नमोस्तुते सर्वलक्ष्मी नमोस्तुते सर्वलक्ष्मी नमोस्तुते अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् सर्वलक्ष्मी नमोस्तुते सर्वलक्ष्मी नमोस्तुते सर्वलक्ष्मी नमोस्तुते सर्वलक्ष्मी नमोस्तुते अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् सर्वलक्ष्मी नमोस्तुते सर्वलक्ष्मी नमोस्तुते सर्वलक्ष्मी नमोस्तुते सर्वलक्ष्मी नमोस्तुते अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् सर्वलक्ष्मी नमोस्तुते सर्वलक्ष्मी नमोस्तुते सर्वलक्ष्मी नमोस्तुते सर्वलक्ष्मी नमोस्तुते रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् गजलक्ष्मी नमोस्तुते गजलक्ष्मी नमोस्तुते गजलक्ष्मी नमोस्तुते गजलक्ष्मी नमोस्तुते रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् गजलक्ष्मी नमोस्तुते गजलक्ष्मी नमोस्तुते गजलक्ष्मी नमोस्तुते गजलक्ष्मी नमोस्तुते रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् गजलक्ष्मी नमोस्तुते गजलक्ष्मी नमोस्तुते गजलक्ष्मी नमोस्तुते गजलक्ष्मी नमोस्तुते रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् गजलक्ष्मी नमोस्तुते गजलक्ष्मी नमोस्तुते गजलक्ष्मी नमोस्तुते गजलक्ष्मी नमोस्तुते
च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम् धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम् धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम् धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम् धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम् धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम् धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम् धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम् धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं
यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सन्तानदायिनीं देवीं सन्तानलक्ष्मीं नमाम्यहम् सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सन्तानदायिनीं देवीं सन्तानलक्ष्मीं नमाम्यहम् सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सन्तानदायिनीं देवीं सन्तानलक्ष्मीं नमाम्यहम् सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सन्तानदायिनीं देवीं सन्तानलक्ष्मीं नमाम्यहम् सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते विविधविद्यान् संधात्री बुद्धिसिद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विविधविद्यान् संधात्री बुद्धिसिद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विविधविद्यान् संधात्रीं बुद्धिसिद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विविधविद्यान् संधात्रीं बुद्धिसिद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते सौशील्यां सुखसम्पत्प्रदायिनीं जगन्मातरं सुलभाम् आदिलक्ष्मीं नमाम्यहम् आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते
सुखसम्पत्प्रदायिनीं जगन्मातरं सुलभाम् आदिलक्ष्मीं नमाम्यहम्। आदिलक्ष्मीं नमोऽस्तुते, आदिलक्ष्मीं नमोऽस्तुते, आदिलक्ष्मीं नमोऽस्तुते, आदिलक्ष्मीं नमोऽस्तुते। नित्यसौभाग्यसौशील्यां सुखसम्पत्प्रदायिनीं जगन्मातरं सुलभाम् आदिलक्ष्मीं नमाम्यहम्। आदिलक्ष्मीं नमोऽस्तुते, आदिलक्ष्मीं नमोऽस्तुते, आदिलक्ष्मीं नमोऽस्तुते, आदिलक्ष्मीं नमोऽस्तुते। नित्यसौभाग्यसौशील्यां सुखसम्पत्प्रदायिनीं जगन्मातरं सुलभाम् आदिलक्ष्मीं नमाम्यहम्। आदिलक्ष्मीं नमोऽस्तुते, आदिलक्ष्मीं नमोऽस्तुते, आदिलक्ष्मीं नमोऽस्तुते, आदिलक्ष्मीं नमोऽस्तुते। सर्वशक्तिस्वरूपाञ्च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीदेवी विजयलक्ष्मीं नमाम्यहम्। विजयलक्ष्मीं नमोऽस्तुते, विजयलक्ष्मीं नमोऽस्तुते, विजयलक्ष्मीं नमोऽस्तुते, विजयलक्ष्मीं नमोऽस्तुते। सर्वशक्तिस्वरूपाञ्च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीदेवी विजयलक्ष्मीं नमाम्यहम्। विजयलक्ष्मीं नमोऽस्तुते, विजयलक्ष्मीं नमोऽस्तुते, विजयलक्ष्मीं नमोऽस्तुते, विजयलक्ष्मीं नमोऽस्तुते। सर्वशक्तिस्वरूपाञ्च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीदेवीं विजयलक्ष्मीं नमाम्यहम्। विजयलक्ष्मीं नमोऽस्तुते, विजयलक्ष्मीं नमोऽस्तुते, विजयलक्ष्मीं नमोऽस्तुते, विजयलक्ष्मीं नमोऽस्तुते। सर्वशक्तिस्वरूपाञ्च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीदेवीं विजयलक्ष्मीं नमाम्यहम्। विजयलक्ष्मीं नमोऽस्तुते, विजयलक्ष्मीं नमोऽस्तुते, विजयलक्ष्मीं नमोऽस्तुते, विजयलक्ष्मीं नमोऽस्तुते। अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। सर्वलक्ष्मीं नमोऽस्तुते, सर्वलक्ष्मीं नमोऽस्तुते, सर्वलक्ष्मीं नमोऽस्तुते, सर्वलक्ष्मीं नमोऽस्तुते। अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। सर्वलक्ष्मीं नमोऽस्तुते, सर्वलक्ष्मीं नमोऽस्तुते, सर्वलक्ष्मीं नमोऽस्तुते, सर्वलक्ष्मीं नमोऽस्तुते। अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। सर्वलक्ष्मीं नमोऽस्तुते, सर्वलक्ष्मीं नमोऽस्तुते, सर्वलक्ष्मीं नमोऽस्तुते, सर्वलक्ष्मीं नमोऽस्तुते। अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। सर्वलक्ष्मीं नमोऽस्तुते, सर्वलक्ष्मीं नमोऽस्तुते, सर्वलक्ष्मीं नमोऽस्तुते,
साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् गजलक्ष्मीं नमोऽस्तुते गजलक्ष्मीं नमोऽस्तुते गजलक्ष्मीं नमोऽस्तुते गजलक्ष्मीं नमोऽस्तुते रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् गजलक्ष्मीं नमोऽस्तुते गजलक्ष्मीं नमोऽस्तुते गजलक्ष्मीं नमोऽस्तुते गजलक्ष्मीं नमोऽस्तुते रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् गजलक्ष्मीं नमोऽस्तुते गजलक्ष्मीं नमोऽस्तुते गजलक्ष्मीं नमोऽस्तुते गजलक्ष्मीं नमोऽस्तुते रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् गजलक्ष्मीं नमोऽस्तुते गजलक्ष्मीं नमोऽस्तुते गजलक्ष्मीं नमोऽस्तुते गजलक्ष्मीं नमोऽस्तुते धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम् धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम् धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम् धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम् धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते धनलक्ष्मीं नमोऽस्तुते पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम् धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम् धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं
धान्यलक्ष्मीं नमाम्यहम् धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम् धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते धान्यलक्ष्मीं नमोऽस्तुते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते धैर्यलक्ष्मीं नमोऽस्तुते पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सन्तानदायिनीं देवीं सन्तानलक्ष्मीं नमाम्यहम् सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सन्तानदायिनीं देवीं सन्तानलक्ष्मीं नमाम्यहम् सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सन्तानदायिनीं देवीं सन्तानलक्ष्मीं नमाम्यहम् सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सन्तानदायिनीं देवीं सन्तानलक्ष्मीं नमाम्यहम् सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते सन्तानलक्ष्मीं नमोऽस्तुते विविधविद्यान् संधात्री बुद्धिसिद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् विद्यालक्ष्मीं नमोऽस्तुते
विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विविध विद्यान् संधात्री बुद्धिसिद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विविध विद्यान् संधात्रीं बुद्धिसिद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विविध विद्यान् संधात्रीं बुद्धिसिद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते विद्यालक्ष्मीं नमोऽस्तुते सौशील्यां सुखसम्पत्प्रदायिनीं जगन्मातरं सुलभाम् आदिलक्ष्मीं नमाम्यहम् आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते नित्यसौभाग्यसौशील्यां सुखसम्पत्प्रदायिनीं जगन्मातरं सुलभाम् आदिलक्ष्मीं नमाम्यहम् आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते नित्यसौभाग्यसौशील्यां सुखसम्पत्प्रदायिनीं जगन्मातरं सुलभाम् आदिलक्ष्मीं नमाम्यहम् आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते नित्यसौभाग्यसौशील्यां सुखसम्पत्प्रदायिनीं जगन्मातरं सुलभाम् आदिलक्ष्मीं नमाम्यहम् आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते आदिलक्ष्मीं नमोऽस्तुते सर्वशक्तिस्वरूपाञ्च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीदेवी विजयलक्ष्मीं नमाम्यहम् विजयलक्ष्मीं नमोऽस्तुते विजयलक्ष्मीं नमोऽस्तुते विजयलक्ष्मीं नमोऽस्तुते विजयलक्ष्मीं नमोऽस्तुते सर्वशक्तिस्वरूपाञ्च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीदेवी विजयलक्ष्मीं नमाम्यहम् विजयलक्ष्मीं नमोऽस्तुते विजयलक्ष्मीं नमोऽस्तुते विजयलक्ष्मीं नमोऽस्तुते विजयलक्ष्मीं नमोऽस्तुते सर्वशक्तिस्वरूपाञ्च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीदेवीं विजयलक्ष्मीं नमाम्यहम् विजयलक्ष्मीं नमोऽस्तुते विजयलक्ष्मीं नमोऽस्तुते
श्रीदेवीं विजयलक्ष्मीं नमाम्यहम् विजयलक्ष्मीं नमोऽस्तुते विजयलक्ष्मीं नमोऽस्तुते विजयलक्ष्मीं नमोऽस्तुते विजयलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् सर्वलक्ष्मीं नमोऽस्तुते सर्वलक्ष्मीं नमोऽस्तुते सर्वलक्ष्मीं नमोऽस्तुते सर्वलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् सर्वलक्ष्मीं नमोऽस्तुते सर्वलक्ष्मीं नमोऽस्तुते सर्वलक्ष्मीं नमोऽस्तुते सर्वलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् सर्वलक्ष्मीं नमोऽस्तुते सर्वलक्ष्मीं नमोऽस्तुते सर्वलक्ष्मीं नमोऽस्तुते सर्वलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मी समाहार स्वरूपान्तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् सर्वलक्ष्मीं नमोऽस्तुते सर्वलक्ष्मीं नमोऽस्तुते सर्वलक्ष्मीं नमोऽस्तुते सर्वलक्ष्मीं नमोऽस्तुते दारिद्र्यदुःखहारिणी समृद्धिरपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मी स्तुतेर्भवेत् अष्टलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मीं नमोऽस्तुते दारिद्र्यदुःखहारिणी समृद्धिरपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मी स्तुतेर्भवेत् अष्टलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मीं नमोऽस्तुते दारिद्र्यदुःखहारिणी समृद्धिरपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मी स्तुतेर्भवेत् अष्टलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मीं नमोऽस्तुते दारिद्र्यदुःखहारिणी समृद्धिरपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मी स्तुतेर्भवेत् अष्टलक्ष्मीं नमोऽस्तुते अष्टलक्ष्मीं नमो